वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं व्याहरामि। अहं डॉक्टर पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां पुरतः परम लघु मंजुषायां षष्ठः पाठः भवति लक्षणानिरासः व्यञ्जनानिरूपणं च। तत्र पाठ्यांश तत्त्वानि भवन्ति लक्षणा विषये मीमांसकाभिमतं प्राचीन नैयायिकोक्त लक्षित लक्षणा प्रकारांतरेण लक्षणायाः भेद निरूपणं लक्षणायाः निरासः ग्रंथकार मते व्यंजना स्वरूपं व्यंजनायाः आवश्यकता निरूपणं व्यंजना विषये नैयायिक मत खंडनं च। इतः पूर्वस्मिन् पाठे भवद्भिः वृत्तेः द्वितीयस्य भेदस्य लक्षणायाः विषये पठितमासीत्। तत्रत्यं किञ्चित् स्मारयामि। तत्र शक्य संबंधो लक्षणेति लक्षणास्वरूपम् उक्त्वा तस्याः केचन भेदाः गौणी शुद्धा च इति तथैव अजहल लक्षणा जहल लक्षणा च इति एतत् सर्वं निरूपितम्। तत्रैव पाठे तात् स्यात् तथैव ताद्धर्म्यात् इत्यादि कारिकया लक्षणायाः निमित्तानि अपि अस्माभिः प्रदर्शितानि। एवमेव अन्वयानुपपत्ति प्रतिसन्धानं लक्षणाबीजं केषाञ्चन मतम् आदौ अनूद्य तात्पर्यानुपपत्ति प्रतिसन्धानं च लक्षणाबीजं तदेव स्वीकार्यम् इति ग्रंथोक्त दिशा सर्वं प्रतिपाद्य अन्ते जहद जहल लक्षणाख्यः कश्चन भेदः अंगीक्रियते प्राचीनैः वेदान्तिभिश्च तत्त्वमसि इति महावाक्यस्थले तद्विषयेपि सुष्ठु प्रतिपादितं सुष्ठु भवद्भिः ज्ञातं च। अद्यतन पाठे अस्माभिः लक्षणाया विषये मतान्तरं प्रदर्श्य प्रकारान्तरेण तस्याः अन्येपि भेदाः भवन्ति इति निरूपयिष्यते। तत्र शक्य संबंधो लक्षण इति मते शक्तत्वस्य पदस्यैव संभवात् वाक्येषु लक्षणा न स्याद् अतः अयं विचारः मीमांसकमतरीत्या करिष्यते। ततः प्रकारान्तरेण लक्षणायाः अन्यान् भेदान् निरूप्य वैयाकरणैः लक्षणा नाङ्गीक्रियते। शक्तेरैव प्रसिद्धा प्रसिद्धरूप भेदद्वय कल्पनात् इति विचारः ग्रन्थकारमतरीत्या। ततः अग्रे अस्मिन्नैव पाठे शक्तेः तृतीयस्य व्यंजनाख्य भेदस्य विचारोऽपि करिष्यते। एवञ्च यथोक्तं मुख्याः प्रतिपाद्यमानाः अंशाः अत्र सन्ति। वाक्येष्वपि लक्षणा स्वीकारात् स्वबोध्य संबंधो लक्षणा इति मीमांसक अभिमत लक्षणा स्वरूपं प्रयोजनवति रूढः च इति भेद निरूपणं ग्रंथकार मतरीत्या लक्षणायाः निरासः व्यंजना निरूपणं तस्याः आवश्यकता च तत्र नैयायिक मतानुवादोऽपि करिष्यते। अधुना लक्षणा विषयक मीमांसक मतानुवादः प्रस्तूयते आदौ। तत्र एतावता स्वशक्य संबंधो लक्षणेति तार्किक सम्मतं लक्षणास्वरूपं भवद्भिः अधिगतम्। तत्र मते शक्य संबंधो लक्षणेति स्वीकारे वाक्ये लक्षणा न संभवति। यतः तत्र अस्माभिः निरूपितमासीत् यत् शक्य संबंधो नाम शक्यार्थ संबंधत्वं लक्षणा इति। शक्यार्थो हि शक्त्युपस्थापितः अर्थः शक्तत्वं च पदस्यैव न तु वाक्यस्य। नैयायिकैश्च वाक्ये शक्तिः नाङ्गीक्रियते अतः तन्मते वाक्ये लक्षणायाः असंभवात् मीमांसकाः वाक्ये लक्षणां साधयितुं लक्षणास्वरूपम् इत्थं वर्णयन्ति। स्वबोध्य संबंधो लक्षणा इति। तत्र समन्वयं कुर्मः। स्वं नाम वाक्यादि तेन बोध्यः बोध विषयः यो अर्थः पदार्थो वाक्यार्थो वा तेन सह यः संबंधः सामीप्यादि स्थितिः तल्लक्षणावृत्ति विषयः इति मीमांसकाः इति केचिदिति कृत्वा ग्रंथकारेण तत्र आरब्धम्। स्वबोध्य संबंधो लक्षणा इति मूले वर्तते। अयं हि गभीरायां नद्यां घोषः इत्यादि वाक्येषु अपेक्षितः। अतः अवश्यम् अभ्युपेयोमिति तन्मतं वर्तते। स च पदलक्षणायां कथमपि न संभवति। तत्र हि गभीरत्व विशिष्टाया नदी तत्तीरे घोषः इत्यर्थः सम्मतः। तत्र वाक्ये गभीरायां नद्याम् इत्यत्र सप्तम्यन्तार्थयोः समान विभक्तिकत्वात् अभेदान्वयः इष्टः। अत्र यदि गभीर पदे तीरलक्षणा क्रियते तदा तीराभिन्ना नदी इति बोधः स्यात्। स च असंगतः। तीरनद्योः अभेदस्य बाधात् अनन्वयापत्तिरूप दोषश्च तत्र भवति। अस्तु तर्हि नदीपदे तीरलक्षणा स्वीक्रियताम् इति चेत् तदपि न संभवति। तथा सति गभीराभिन्नं तीरमिति बोधः स्यात् किन्तु न हि तीरं गभीरं गभीरत्वं तु नद्याः धर्मः। अतः तत्रापि
अनन्वयापत्ति रूप दोषः अस्ति एव, एवं तर्हि प्रत्येकं पदद्वये लक्षणा स्वीक्रियतामिति गभीरपदस्य गभीरतीरे नदीपदस्य नदीतीरे इति वा इति चेत् एवमपि गभीरतीराभिन्नं यन्नदीतीरं तत्र घोषः इति बोधः स्यात्, न तु अभीष्टः गभीराभिन्नः इत्युक्ते गभीरत्वविशिष्टनदीतीरे घोषः इति। तेन मतमिदमपि न युक्तम्। यदि च उच्येत नदीपदस्यैव गभीरनदीतटे लक्षणा भवतु, गभीरपदं तात्पर्यग्राहकं भवतु इति, तथापि अत्र मते विनिगमनाविरहात् गभीरपदस्य लक्षणा नदीपदं च तात्पर्यग्राहकम् इत्यपि वक्तुं शक्यते। अतः इदमपि न समीचीनम्। एतत् सर्वविध अनुपपत्ति परिहाराय एव मीमांसकैः स्वबोध्यसम्बन्धो लक्षणा इति स्वीकृतम्। तेन समुदाये लक्षणा एवं च प्रकृते गभीरायां नद्यामिति समुदायेन बोध्यः यः अर्थः गभीरत्वावच्छिन्न नदी पदार्थः तस्य सम्बन्धः तीरे इति गभीरायां नद्यां घोषः इति वाक्येन गभीराभिन्न नदी तीरे घोषः इत्यर्थः लक्षणया सिद्ध्यति। इतः परं मीमांसकमतम् अनूद्य प्राचीन नैयायिकाभिमत लक्षित लक्षणा काचित् वर्तते तैः स्वीकृता तदुच्यते। यत्र तु शक्यार्थस्य परंपरा रूप संबंधः लक्षणा सा लक्षित लक्षणा इति प्राचीन नैयायिकैः कश्चित् अपरपि भेदः वृत्तेः अंगीक्रियते। यथा द्विरेफादि पदेषु तदुक्तं ग्रन्थे द्विरेफ पदस्य स्वलक्ष्य भ्रमर शब्दवाच्यार्थे लक्षणायां लक्षित लक्षणा इति व्यवहारः स्वबोध्य पदवाच्यत्वं च संबंधः इति। अत्र इत्थं समन्वयः स्वं नाम द्विरेफ पदं तल्लक्ष्यं लक्षणा विषयः भ्रमर शब्दः तद्वाच्यार्थः मधुपः तस्मिन् मधुपे अर्थे लक्षणा इति। अत्र द्विरेफो रौति इत्यादि स्थले द्वौ रेफौ यस्य भ्रमर शब्दस्य तस्य च रौति क्रियायां कर्तृत्वानन्वय अनुपपत्त्या तात्पर्य अनुपपत्त्या वा लक्षित लक्षणया भ्रमर पदवाच्यः मधुपः बुध्यते। अस्य अयमाशयः द्विरेफ इति पदं द्वौ रेफौ यत्र यस्य वा इति व्युत्पत्त्या योगार्थत्वेन प्रथमं रेफद्वययुक्तं पदं बोधयति। ततश्च लक्षणया रेफद्वययुक्तत्वेन भ्रमरपदं लक्षयति। लक्षिते च इत्थं द्विरेफ पदात् भ्रमर शब्दे तस्य वाच्यार्थभूतं मधुपार्थं बोधयति। तेन लक्षिते लक्षितस्य वा लक्षणा इति अत्र लक्षित लक्षणा इति स्वीकृतम्। इयं हि शक्यार्थस्य परंपरा संबंध रूपा इति एतद् अंगीकुर्वतां मतम्। स्वबोध्य पदवाच्यत्वं च अत्र स्वं नाम द्विरेफ पदं तद्बोध्यं भ्रमर पदं तद्वाच्यत्वं भ्रमरूपार्थे इति समन्वयः। भ्रमर पदे लक्षणायाः अभावे तु तस्य यः अर्थः मधु रूपार्थः तस्य द्विरेफ पदनिष्ठवृत्त्या अनुपस्थापितत्वेन द्विरेफौ रौति इत्यादौ रौति क्रियायां कर्तृत्वान्वय एव न स्यादिति द्विरेफ पदस्य लक्षित लक्षणांगीकार्य। वैयाकरणास्तु द्विरेफ पदेन रथंतरवत् रूढिशक्त्यैव भ्रमरार्थो बोध्यते यद्वा पदनिष्ठ रेफद्वय स्वार्थे आरोपात् तत्संबंधितया एव तेन भ्रमरबोधः इति वदन्ति। इत्थञ्च रूढिशक्त्या योगशक्त्या वा द्विरेफ पदात् भ्रमरार्थबोधः इति तेषां मतम्। अतएव कोशेष्वपि द्विरेफ शब्दः भ्रमरपर्यायतया पठितः संगच्छते इति लक्षितलक्षणायाः स्वरूपम् उक्तम्। अधुना ग्रन्थकारेण प्रकारान्तरेण लक्षणायाः भेदनिरूपणं क्रियते। केचित् प्रकारान्तरेण प्रयोजनवती रूढा च इति भेदेन लक्षणा द्विविधा इति वदन्ति। साहित्यशास्त्रविदामिदं मतं। तथा हि प्रयोजनवती रूढा च लक्षणा द्विविधा मता इति तत्र उक्तम्। एतद् भेदद्वयं कविसम्प्रदायानुसारेण रूढिर्नाम प्रसिद्धिः तामाश्रित्य विशिष्टप्रयोजनाभावे या भवति सा निरूढा या तु किञ्चित् विशेषप्रयोजनमाश्रित्य भवति सा प्रयोजनवती। तद्वयं ग्रन्थकारः क्रमेण व्याख्याति। तत्रादौ निरूढा लक्षणा। असति प्रयोजने शक्यसम्बन्धो निरूढा लक्षणा इति। अर्थात प्रयोजनाभावे शक्यार्थ बाध प्रतिसंधान पूर्वकं शक्यार्थ संबंध्य परार्थ बोधे निरूढ लक्षणा। यथा त्वचा ज्ञातम् इत्यत्र त्वगिन्द्रिये लक्षणा। अत्र हि त्वचि चैतन्याभावेन
ज्ञानक्रियायाः अनन्वयात् मुख्यार्थबाधेन रूढ्या स्पर्शगुणवती त्वगिन्द्रिये लक्षणा भवति। वस्तुतः इयं शक्यापरपर्याया शक्तिरेव, न तु तद्विलक्षणेति ग्रन्थकार नागेशमतम्। शक्तिर्हि अनादितात्पर्यवशात् कमप्यर्थं बोधयति तद्वद् निरूढलक्षणापि अनादितात्पर्यवशादेव तत्तदर्थान् बोधयति। यथा हि त्वक्शब्दः चर्मणि अर्थे प्रसिद्धः तथैव त्वगिन्द्रियेपि। अनेन स्पष्टं यत् त्वचा ज्ञातमित्यादौ शक्त्यैव निर्वाह संभवात् न लक्षणायाः प्रसक्तिः। प्रयोजनवती लक्षणा इति द्वितीयः भेदः प्रकारान्तरेण उच्यते। सति प्रयोजने शक्य संबंधः प्रयोजनवती लक्षणा। सत्यपि वाचक शब्दे किमपि प्रयोजनमाश्रित्य तत्सिद्धये प्रयुज्यमाना प्रयोजनवती लक्षणा इत्यर्थः। यथा गंगायां घोषः इत्यत्र गंगापदे तीरलक्षणा। सत्यपि तीरस्य वाचके शब्दे तदुपेक्ष्य गंगागत शैत्य पावनत्वादि प्रतीति रूप प्रयोजनमाश्रित्य तत्सिद्धये गंगापदे लक्षणायाः अंगीकारः। तत्र लक्षणया गंगातीरे इति बोधः स्वीक्रियते। एवञ्च गंगागत शैत्य पावनत्वादि प्रतीतिरेव अत्र प्रयोजनं लक्षणायाः। सामीप्यं हि अत्र लक्ष्यतावच्छेदकम्। अत्र कश्चन प्रश्नः मनसि उदेति। केवलात् तीरपदात् तीरे घोषः इति प्रयुक्ते सति सा प्रतीतिः भवतु, अथवा गंगातीरे घोषः इति वा प्रयुज्यताम्। तेनैव शैत्यपावनत्वादि प्रतीतिरूप प्रयोजने सिद्धे किमर्था लक्षणा इति। अत्र समाधानमित्थमुच्यते। केवलात् तीरपदात् तीरे घोषः इति प्रयुक्ते सति सा प्रतीतिः भवतु इति तु वक्तुं न शक्यते। तीरमात्रे हि तादृशार्थबोधन सामर्थ्याभावात् तथैव तीरे शैत्यपावनत्वादिकं न साक्षात् लक्ष्यते। एवं तर्हि गंगातीरे घोषः इति वा प्रयुज्यतामिति चेत् तदपि न संभवति। यतः गंगायाः सुदूरवर्तिनी तीरे शैत्यपावनत्वादि प्रतीतिः नैव जायते, यथा गंगायां घोषः इति प्रयुक्ते सति भवति। गंगायां घोषः इति प्रयुज्यमाने तु तीरे लक्षणा स्वीक्रियते। तेन गंगागत शैत्यपावनत्वादि गुणाः तीरे आरोप्यन्ते सामीप्यात्। तस्मात् शैत्यपावनत्वादि प्रतीति रूप प्रयोजनमाश्रित्य प्रकृते लक्षणाङ्गीक्रियते। सा च प्रतीतिः तीरे घोषः इति गंगातीरे घोषः इति वा प्रयुक्ते कथमपि न संभवति। तत्र तादृशार्थस्य असंभव एव, यतः यत् प्रयोजनमाश्रित्य अत्र लक्षणा वक्तव्या सा तु गंगायां घोषः इति प्रयुक्ते सत्येव भवति। एतत् प्रयुक्ते सत्यैव तत्र मुख्यार्थबाधः तात्पर्यानुपपत्तिः अन्वयानुपपत्तिः प्रतिसन्धानं वा वक्तुं शक्यते। न हि तीरे घोषः इति गंगातीरे घोषः इति वा प्रयुक्ते सति तत्र मुख्यार्थबाधः कश्चिद् वर्तते। नापि तात्पर्यानुपपत्तिः अन्वयानुपपत्तिर्वा येन किमपि प्रयोजनं सिद्ध्यति यदाश्रित्य लक्षणा अत्र स्वीकर्तव्या भवेत्। गंगायां घोषः इति प्रयुज्यमाने तु तत्र घोषस्य असंभवात् सामीप्यात् लक्षणया गंगातीरे घोषः इति लक्षणापर्यन्तम् अर्थानुधावनस्य अपेक्षा वर्तते। तत्र च गंगागत शैत्य पावनत्वादि प्रतीति रूप प्रयोजनमपि तेन सिद्ध्यति। एवमेव गौर्वाहिक इत्यत्र वाहिके गवाभेदेन जाड्यमान्द्यातिशय प्रतीतिः लक्षणायाः प्रयोजनम्। सादृश्यं च अत्र लक्ष्यतावच्छेदकम्। सादृश्यं तु गोवाहिकयोः समान जाड्यमान्द्यादि धर्मवत्वम्। गौर्वाहिकः इत्यत्र गोपदस्य वाहिकपदेन अन्वयाभावात् उभयोः जाड्यमान्द्यादि धर्मसादृश्येन लक्षणा भवति, यस्याः प्रयोजनं वाहिकस्य गवाभेद प्रत्ययः एव। एवमेव कुन्ताः प्रविशन्ति इत्यत्रापि भीति पलायमान वाक्ये कुन्त विशिष्ट पुरुषे कुन्तगत तेक्ष्ण्य प्रतीतिः प्रयोजनम् अनया रीत्या एषु स्थलेषु प्रयोजनवती लक्षणा भवति इति केषाञ्चन मतम् अत्र अनूदितं ग्रन्थकारेण। अधुना ग्रन्थकारः नागेशः अस्माकं मते शाब्दिकानां मते लक्षणा नैव भवति इति प्रतिपादयितुम् आरभते। एवञ्च एतावता प्रबन्धेन ग्रन्थकारेण तार्किकानां मीमांसकानाम् अन्येषाञ्च मते लक्षणया किं स्वरूपं के च तस्याः भेदाः इत्येतत् सर्वम् अनूद्य सः
अत्र प्रतिपादितवान्, परन्तु स्वयं ग्रन्थकारः लक्षणां न मनुते। तस्य मते लक्षणा नास्ति एव, तत्र च प्रमाणं सर्वे सर्वार्थवाचका इति भाष्यवचनम्। ग्रन्थकर्तुः अयम् अभिप्रायः यत् सतितात्पर्ये सर्वे शब्दाः सर्वान् अर्थान् अभिधातुं समर्थाः। तेन गंगापदं जलप्रवाह विशेषे यथाशक्तं तथैव तीरेपि यद्येवं तर्हि गंगापदात् घटादीनामपि बोधः भवतु इति शंकावसरस्तु न भवति अत्र। यतः ग्रन्थकारेण उक्तं सतितात्पर्ये नाम तात्पर्यस्य शक्तिनियामकत्वात् घटादि विषये तात्पर्याभावात् न गंगापदात् घटादीनां बोधापत्तिः। एतत् सर्वम् इतोपि स्पष्टतया विवेच्यते अनुपदमेव। एवञ्च एतन्मते वृत्तिद्वय कल्पनायाः आवश्यकता एव नास्ति, शक्त्यैव तत्र निर्वाह संभवादिति मुख्यः अंशः लक्षणानिरासे। वृत्तिद्वयावच्छेदक कल्पने तु गौरवं भवति, तद्धि क्वचित् शाब्दबोधं प्रति शक्तिज्ञानजन्योपस्थितिः कारणं, क्वचित् शाब्दबोधं प्रति च लक्षणाज्ञानजन्योपस्थितिः कारणम् इति स्वीकार्यम्। वैयाकरणमते तु उभयत्रापि शक्तिज्ञानजन्योपस्थितिः कारणम् इति लाघवम्, किंच लक्षणावृत्ति स्वीकारे कार्यकारणभावस्य प्रत्येकं व्यभिचारः शक्तिज्ञानजन्योपस्थितिं विनापि लक्षणाज्ञानजन्योपस्थितितः शाब्दबोध उदयात्। तथा हि घटमानय इत्यत्र घटस्य शक्तिज्ञानजन्योपस्थिति सत्त्वेपि तस्य लक्षणाज्ञानजन्योपस्थितिर्नास्ति। एवमेव गंगायां घोषः इत्यत्र लक्षणाज्ञानजन्योपस्थितिः सत्त्वेपि शक्तिज्ञानजन्योपस्थितिर्नास्ति इति व्यभिचारः भवति। कारणसत्त्वेपि कारणासत्त्वेपि कार्यदर्शनात् व्यभिचारः इत्यर्थः। वैयाकरणानां मते तु लक्षणायाः अभावे शक्तिज्ञानजन्योपस्थितिरिति एकमेव कारणं शाब्दबोधं प्रति इति लाघवम्। शक्य लक्ष्य उभयत्रापि पदशक्तेः सत्त्वात् शक्तिज्ञानजन्योपस्थितिः शाब्दबोध कारणमिति एक एव कार्यकारणभावः कल्प्यः इत्यभिप्रायः। किंच मुख्यवृत्त्यैव कार्यसंभवे जघन्यवृत्तेः नाम लक्षणाख्य गौणवृत्तेः कल्पना अन्याय्या इति। अत्र पुनः कश्चन प्रश्नः, यदि वृत्तिद्वय कल्पनं न स्यात् तर्हि कथं गंगादिपदात् तीराद्यर्थ प्रतीतिः इति। अत्र उत्तरम्, एतादृश प्रश्नकर्ता भवान् वस्तुतः भ्रान्त एव एतद्विषये। यतः इयम् उक्तिः पूर्वपक्षिणम् उद्दिश्य अस्माभिः क्रियते। यतः सर्वे सर्वार्थवाचका इति भाष्यं तत्र प्रमाणमस्ति, ततः न शङ्कावसरः एतादृश प्रश्नस्य। तेनैव प्रवाह तीर उभयरूप शक्त्यार्थस्य प्रतीतिर्भवति। तथा हि शक्तिर्द्विधा, प्रसिद्धा अप्रसिद्धा च। तत्र प्रसिद्धात्वं तु आमन्द बुद्धि वेद्यात्वं, सहृदय हृदय मात्र वेद्यात्वं च अप्रसिद्धात्वं। तेन गंगादिपदानां प्रवाहादौ प्रसिद्धा शक्तिः, तीरादौ च अप्रसिद्धा एवं सर्वम् उपपन्नमेव। तस्मात् शक्त्यैव निर्वाह संभवे सर्वत्रापि शक्ति लक्षणारूप वृत्तिद्वय कल्पनम् अनुचितम् इति ग्रन्थकर्तुः अभिप्रायः। पुनः एवं प्रश्नः, तर्हि यदि सर्वे सर्वार्थवाचकाः तर्हि घटपटात् पटस्य बोधः कुतो न भवति इति। तत्र एवं समाधानम् अस्माभिः उच्यते, सर्वे सर्वार्थवाचका इत्यत्र अस्माभिः सतितात्पर्ये इति विशेषणं दत्तं। तेन यस्य कस्यचित् शब्दस्य यस्मिन् अर्थे तात्पर्यं तत्तदर्थ एव बोधविषयः भवति, नान्यः। तथा हि गंगादिपदे प्रयुक्ते गंगापदस्य प्रवाहे तीरे च तात्पर्यस्य सत्त्वात् उभयार्थ प्रतीतिः, घटशब्दस्य तु न कुत्रापि पटरूपार्थे तात्पर्यम्। अतः न घटपदात् पटप्रत्ययः। तात्पर्यञ्च अत्र नास्माकं कपोलकल्पना अपितु ऐश्वरं देवता महर्षिलोकवृद्ध परंपरातः अस्मदादिभिर्लब्धमिति सर्वं सुस्थम् इत्यनया रीत्या लक्षणानिरूपणं समाप्तम्। अधुना तृतीया वृत्तिः भवति व्यञ्जनावृत्तिः। तद्विषये मतम् उपस्थाप्यते। तत्र ग्रन्थकारः कोऽयं व्यञ्जनाख्यः पदार्थः इति नैयायिकमनोविद्यमानं प्रश्नं मनसि निधाय व्यञ्जनास्वरूपं निरूपयति।
यतः नैयायिकैः व्यञ्जना न स्वीक्रियते इति अग्रे अस्माभिः प्रतिपादयिष्यते अस्मिन्नेव पाठे। तस्मात् नैयायिक मनोविद्यमानं प्रश्नं मनसि निधाय एवं कथयति मुख्यार्थबाध निरपेक्ष बोधजनकः मुख्यार्थ संबद्धा संबद्ध साधारणः प्रसिद्धा प्रसिद्धार्थ विषयकः वक्त्रादि व्यापार वैशिष्ट्य ज्ञान प्रतिपाद्युद्बुद्धः संस्कार विशेषो व्यञ्जना लक्षणस्य विवेचनं कुर्मः। मुख्यार्थस्य शक्यार्थस्य बाधः नाम अन्वयानुपपत्त्या तात्पर्यानुपपत्त्या उभयविध अनुपपत्त्या वा परस्पर संबंध निरूपकाणां पदार्थानां तात्पर्य विषयीभूत संबंधेन एक पदार्थे अपर पदार्थाभाव इति वार्थः। तन्निरपेक्षः यः बोधः ज्ञानं तस्य जनकः नाम हेतुः अस्य संस्कार विशेषो व्यञ्जना इत्यत्र अन्वयः कर्तव्यः। एवञ्च यतः लक्षणा तावत् मुख्यार्थ बाधे एव भवति व्यञ्जना तु तन्निरपेक्षतया भवति इति एतावता कथितस्य अभिप्रायः। एवमेव मुख्यार्थेन वाच्यार्थेन संबद्धः संपृक्तः असंबद्धः असंपृक्तश्च यौ अर्थौ तयोः साधारणः समानो वा संस्कार विशेषो व्यञ्जना इति। अत्रापि लक्षणायां मुख्यार्थ संबद्धता अपरिहार्या भवति, व्यञ्जनायां तु उभयत्र सामान्यं। संबद्धत्व असंबद्धत्वयोः गंगायां घोष इत्यत्र शैत्यपावनत्वादिः गंगापदस्य प्रवाह रूप मुख्यार्थ संबद्धः निश्वासान्धः इवादर्शः इत्यत्र असंबद्धः अप्रकाशत्व रूप व्यंग्यार्थः तद्विषयः। एतेन व्यञ्जना लक्षणाभिन्नैव न तया गतार्थः इति आयातम्। एवमेव प्रसिद्धा प्रसिद्धार्थ विषयकः इति दलमपि तत्र अस्ति। तर्हि प्रसिद्धा प्रसिद्धार्थ विषयकः संस्कार विशेषः इत्यनेन किं सूचितम् इत्युक्तौ यत् शक्तिः प्रसिद्धार्थ विषया भवति, व्यञ्जना तु प्रसिद्धा प्रसिद्धार्थ उभय विषया। यथा राजत्युमावल्लभः इत्यत्र उमावल्लभत्वं शङ्करस्यापि प्रसिद्धमेव यद्धि व्यञ्जनायाः विषयः। तदेव ग्रन्थकारेण उक्तं प्रसिद्धा प्रसिद्धार्थ विषयकः। प्रसिद्धः नाम शक्यत्वेन सर्वज्ञातः, अप्रसिद्धः नाम लक्ष्यत्वेन सहृदयैरेव गृहीतश्च यः अर्थः। तयोः अन्यतरो विषयो यस्य सः तादृशः। अयम् अप्रसिद्धार्थो हि वक्त्रादिवैशिष्ट्य ज्ञानोत्पन्नः प्रतिभाशालिनामेव बोधविषयः न तु अभिधायाः इव सामान्यजन विषयः इति तदैव वक्त्रादिवैशिष्ट्य ज्ञान प्रतिपाद्युद्बुद्धः इत्यादिना सूचितं मूले। अत्र आदिपदेन बोद्धव्य काकु वाक्य वाच्यान्वय वाच्यान्य सन्निधि प्रस्ताव देशकालादीनां ग्रहणम्। यथोक्तं काव्यप्रकाशेऽपि तृतीय उल्लासे वक्त्र बोद्धव्य काकूनां वाक्य वाच्यान्य सन्निधेः प्रस्ताव देशकालादेर वैशिष्ट्यात् प्रतिभाजुषां योऽर्थान्यार्थ धीः हेतुः व्यापारो व्यक्तिरेव सा इति। अत्र अस्यां कारिकायां काव्यप्रकाशोक्तस्य अयम् अभिप्रायः यं प्रति किंचित् वक्तव्यं स बोद्धव्यः इत्युच्यते, यश्च शब्दशक्यः स वाच्यः इति न पौनरुक्त्यम्। एवञ्च वक्त्रादेः वैशिष्ट्यं नाम वैलक्षण्यम् इतर प्रतिषिद्धो धर्मः इति यावत्। तस्य यज्ञानं तच्च प्रतिभा च ते आदिनी यस्य कौशलकलित समुदायस्य तेन उद्बुद्धः जागरितः यः संस्कार विशेषः स व्यञ्जनापद वाच्यः। एवञ्च वक्त्रादि वैशिष्ट्य हेतुका प्रतिभा संपन्न समवेत वाच्यार्थ वाच्यान्यार्थधीः तद्धेतु व्यापारत्वं व्यञ्जनात्वम् इति सिद्धम्। अत्र संस्कारो हि प्रतिभया उद्बुद्धः वक्त्रादिवैशिष्ट्य ज्ञानञ्च प्रतिभा सहकारी भवति। तेन वक्त्रादिवैशिष्ट्य सहकारेण वासना विशेष रूपा प्रतिभा संस्कार विशेषम् उद्बोधयति। व्यञ्जनायाः प्रतिभाजुषामेव विषयत्वं जन्मान्तर गृहीतत्वञ्च इति स्पष्टम्। व्यञ्जनायाः उपर्युक्त लक्षणे दलचतुष्टयम् अस्ति। तत्र प्रथमेन लक्षणा तावत् मुख्यार्थ बाधे एव भवति, व्यञ्जना तु तन्निरपेक्षतया इति सूचितम्। द्वितीयेन लक्षणायां मुख्यार्थ संबद्धता अपरिहार्या भवति, व्यञ्जनायां तु उभयत्र सामान्यमेवेति प्रतिपादितं। तृतीयेन शक्तितः भिन्ना इति प्रतिपादितं।
यतः शक्तिः केवला प्रसिद्धार्थ विषया इयन्तु प्रसिद्धार्थ विषया चतुर्थेन वक्त्रादिना सहकारिकारणानि प्रदर्शितानि एतेन व्यञ्जना पृथगेव वृत्तिः न सा लक्षणया गतार्था नापि सा शक्तिः इति अग्रे प्रतिपादयामः। तत्र व्यञ्जनायाः अपेक्षा किमर्था वर्तते, व्यञ्जनायाः सद्भावः वैयाकरणानां तदावश्यकत्वं च अधुना अस्मिन् प्रकटे अस्माभिः निरूप्यते। तत्र व्यञ्जनायाः स्वीकारादेव निपातानां द्योतकता स्फोटस्य व्यङ्ग्यता च सिद्ध्यति इति हर्यादिभिः उच्यते। तत्र च कारणं केवलानां निपातानां प्रयोगादर्शनात् तेषां मुख्यार्थाभावेन लक्षणायाः असम्भवात्। यतः लक्षणा तु मुख्यार्थबाधे सत्यैव प्रवर्तते। यदा तु येषां मुख्यार्थ एव नास्ति तर्हि कुतो वा लक्षणायाः प्रसक्तिः। अतएव वैयाकरणैः निपातानां वाचकत्वं वदतां तार्किकानां मतं निरस्य द्योतकत्वं च तेषां प्रतिपादितम्। द्योतकत्वं तु स्वसमभिव्याहृत पदनिष्ठशक्ति व्यञ्जकत्वम् इति उच्यते। तत्र स्वं नाम निपातपदं, यतो हि निपातविषये चर्चा वर्तते, तत्र समन्वयं कुर्मः। स्वं नाम निपातपदं तेन समभिव्याहृतं नाम सहोच्चारितं यत् पदं तत्पदनिष्ठा या शक्तिः तस्याः व्यञ्जकत्वं नाम उद्बोधकत्वम् इति। एवमेव स्फोटात्मकस्य शब्दस्य अर्थस्य च व्यङ्ग्यता नाम प्रतीयमानता च सिद्ध्यति। तदुक्तं हर्यादिभिः निपाताः द्योतकाः केचित् इत्यादि। एवमेव व्यङ्ग्य व्यञ्जकभावेन तथैव स्फोटनादयोः इत्येतत् सर्वं वाक्यपदीये विस्तरेण निरूपितम्। अतः वैयाकरणैः इयं वृत्तिः अवश्यम् अङ्गीकरणीया। इयञ्च नियन्त्रितार्थ विषयक बोधजनकत्वरूपा शब्दव्यञ्जना वक्त्रादिवैशिष्ट्यमूलाया प्रतिभाशालिनाम् अन्यार्थधिः तद्धेतुव्यापाररूपा अर्थनिष्ठा इति द्विविधा। अधुना व्यञ्जनाम् अधिकृत्य नैयायिकाः किं कथयन्ति इति मतं भवतां सविधे प्रस्तूयते। यतो हि व्यञ्जना तावत् नैयायिकैः न स्वीक्रियते। तत् कथमिति अधुना निरूपयामः। नैयायिका हि व्यञ्जना पृथग्वृत्तिः इति न इति कथयन्ति। सापि शक्तिलक्षणान्तरभूता शब्दशक्तिमूला अर्थशक्तिमूला च अनुमानादिना अन्यथा सिद्धा इति वदन्ति। तत्र व्यञ्जके पदे नानार्थबोधकत्वं यदि तदा दूरस्था भूधरा रम्याः इत्यत्र भूधरपदेन शैलानामिव नृपतीनामपि शक्त्यैव बोधो निर्वहेत्। अतः व्यञ्जना शक्त्यन्तरभूता। गङ्गायां घोषः इत्यादौ तु शैत्यपावनत्वादि विशिष्ट प्रतीतिः जहल्लक्षणयैव निर्वहति। तत्र शैत्यपावनत्वादि विशिष्ट तीराधिकरणक घोषतात्पर्येण प्रयुक्तत्वात् तथाविध तीररूपार्थस्य बोधे तत्तात्पर्यानुपत्यात्मक बीजसत्वात् अतः सा लक्षणान्तरभूता भवति इति न तत्र व्यञ्जना स्वीकार्या। शब्दस्य गंगापदस्य या प्रवाहे शक्तिः सैव मूलं यस्याः सा इति शब्दशक्ति मूला व्यञ्जना लक्षणान्तरभूता इति आयातम्। अर्थशक्ति मूला अपि अनुमाने अन्तर्भूता। तथा हि गच्छ गच्छसि चेत्कान्त पन्थानः सन्तु ते शिवाः ममापि जन्म तत्रैव भूयाद् यत्र गतो भवान् इति काचित् उक्तिः वर्तते। काचित् नायिका स्वनायकं प्रति एवं कथयति गच्छन्तं नायकम् उद्दिश्य, गच्छ गच्छसि चेत्कान्त पन्थानः सन्तु ते शिवाः ममापि जन्म तत्रैव भूयाद् यत्र गतो भवान् इत्यादि स्थले, हे प्रिय भवद्गमनोत्तरं मे प्राणवियोगो भविष्यति, अतः न गन्तव्यं भवदा इत्यर्थः यः व्यञ्जनाविषयः सोऽपि अनुमानेन लभ्यते इति कथयन्ति नैयायिकाः। तत्र अनुमानप्रयोगश्च इत्थम्। इयं मदीय गमनोत्तरकालीन प्राणवियोगवती विलक्षणशब्दप्रयोगात्। यतः अनया विलक्षणशब्दप्रयोगः क्रियते इति हेतोः मद्गमनानन्तरं इयं प्राणवियोगवती भविष्यति इति अनुमानेनैव सिद्ध्यति इति कृत्वा सर्वविधा व्यञ्जना शक्तिलक्षणाभ्यां गतार्था इति वदन्ति। अधुना नैयायिक मतस्य खण्डनमस्माभिः क्रियते ग्रन्थकार रीत्या। यथा ग्रन्थकारेण उक्तं तदस्माभिः कथ्यते। पूर्वोक्तरीत्या व्यञ्जनायाः गतार्थतां वदतः नैयायिकान् प्रति अस्माभिः इदमुच्यते यत्
व्यञ्जनायाः स्वरूपकथनवेलायामेव अस्माभिः पूर्वोक्तानाम् अंशानां निराकरणं कृतं। तथा हि व्यञ्जनायाः कथितलक्षणे प्रथमेन दलेन व्यञ्जनान लक्षणया गतार्था इति सूचितं। लक्षणा तावत् मुख्यार्थबाधे एव भवति, व्यञ्जना तु तन्निरपेक्षतया इति सूचितं। तत्र द्वितीयेन लक्षणा मुख्यार्थ संबद्धताम् अपेक्षते, अपरिहार्यतया व्यञ्जना तु उभयसाधारण्येन प्रवर्तते। तृतीयेन शक्तितः भिन्ना इति प्रतिपादितं, यतः शक्तिः केवला प्रसिद्धार्थ विषया, इयं तु प्रसिद्धा प्रसिद्धार्थ विषया। चतुर्थेन वक्त्रादिना सहकारिकारणानि प्रदर्शितानि, तद्धि अर्थनिष्ठव्यञ्जनायाः विषये अपेक्षते। एतेन व्यञ्जना पृथगेव वृत्तिः, न सा लक्षणया गतार्था नापि शक्त्या इति विरमामः अत्र। अनया रीत्या पाठः समाप्तः। पाठस्य सारांशः अधुना उच्यते भवतां दृढीकरणाय। एवञ्च पाठे अस्मिन् ये विषयाः भवद्भिः अधिगताः तेषां पुनः स्मारणम् अस्माभिः संक्षेपेण क्रियते, तेन ते चिरं बुद्धिस्थाः भवेयुः। तत्र भवद्भिः लक्षणाविषये मीमांसकानां मतमधीतं, ते हि स्वबोध्यसम्बन्धो लक्षणा इति वदन्ति। यतः नैयायिकमते वाक्ये शक्तेः अभावात् तत्र लक्षणा न स्यादिति, तदर्थम् अयं यत्नः। एतद्धि गभीरायां नद्यां घोषः इत्याद्यर्थम् आवश्यकं। ततः द्विरेफपदस्य स्वलक्ष्यभ्रमरशब्दवाच्यार्थे लक्षणायां लक्षितलक्षणा इति प्राचीननैयायिक अभिमतायाः लक्षितलक्षणायाः विषये ज्ञातं। ततः प्रकारान्तरेण साहित्यशास्त्रविदाम् अनुरोधेन लक्षणायाः द्वौ भेदौ निरूपितौ। एतदुत्तरं ग्रन्थकारमते लक्षणा निरासः कृतः। ग्रन्थकारो हि शक्तेरेव प्रसिद्धा प्रसिद्धेति भेदद्वयेन प्रसिद्धस्थले प्रसिद्धशक्त्या निर्वाहः, गंगायां घोष इत्यादौ तु अप्रसिद्धस्थले अप्रसिद्धशक्त्या निर्वाहः संभवति इति कृत्वा लक्षणां निराख्यात्। तेन शक्तिलक्षणा उभयस्थले शाब्दबोधे शक्तिरेव कारणत्वम् इति कार्यकारणभावेपि लाघवं भवति इति तत्र प्रादर्शयत् ग्रन्थकारः। अतः परं वृत्तेः तृतीयः भेदः भवति व्यञ्जना, तत्स्वरूपं किमिति ज्ञातं भवद्भिः। व्यञ्जनायाः सद्भावः वैयाकरणानामपि तदावश्यकत्वञ्च, तेन निपातानां द्योतकत्वं स्फोटस्य व्यङ्ग्यता च सिद्ध्यति। अन्ते नैयायिकाः क्वचित् शक्त्या क्वचित् लक्षणया क्वचिच्च अनुमानेन व्यञ्जना गतार्था इति वदन्ति इति नैयायिकमतानुवादपुरस्सरं तत्तद् युक्त्या अस्माभिः खण्डितम्। एवञ्च सर्वं सुष्ठु भवद्भिः ज्ञातम् इति विरमामः। समाप्तः अयं पाठः। शुभम्।